ॐ नमो भगवते वासुदेवाय श्रीमद्भागवतमहापुराणं द्वादशस्कन्धः अथ प्रथमोऽध्यायः राजोवाच स्वधामानुगते कृष्णे यदुवंशविभूषणे कस्य वंशो भवत्पृथ्व्यामे तदा चक्ष्वमे मुने श्रीशुक उवाच योऽन्त्यः पुरञ्जयो नाम भाव्यो बार्हद्रथो नृप तस्यामत्यस्तु शुनको हत्वा स्वामीनमात्मजं प्रद्योतसंज्ञं राजानं कर्ता यत्पालकः सुतः विशाखयूपस्तत्पुत्रो भविता राजकस्ततः नन्दिवर्धनस्तत्पुत्रः पञ्चप्रद्योतना इमे अष्टत्रिंशोत्तरशतं शिशुनागस्ततो भाव्यः काकवर्णस्तु तत्सुतः क्षेमधर्मा तस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विधिसारः सुतस्तस्याजातशत्रुर्भविष्यति दर्भकस्तत्सुतो भावी दर्भकस्याजयः स्मृतः नन्दिवर्धन आजेयो महानन्दिः सुतस्ततः शिशुनागा ते षष्ट्युत्तरशतत्रयं समाभुक्ष्यन्ति पृथिवीं कुरु नृपः महानन्दिसुतो राजन् शूद्रीगर्भोद्भवो बली महापद्मपतिः क्षत्र विनाशकृत ततो नृपा भविष्यन्ति शूद्रप्रायात्स्त्वधार्मिकाः स एकच्छत्रां पृथिवीमनुल्लङ्घितशासनः शासिष्यति महापद्मो द्वितीय इव भार्गवः तस्य चाश्तावु भविष्यन्ति सुमाल्य प्रमुखाः सुताः य इमाम भोक्षन्ति महिम राजा नस्मा शतां शमाः नव नंदान द्विजक कशिद् प्रपन्नानु धरिष्यति जगतिं मूर्या भोक्षन्ति वै कलौ स एव चंद्रगुप्तं वै द्विजो राज्ये भिषेक्ष्यति तत्सुतो वारिसारस्तु ततश्चाशो कवर्धनः सुयशा भवितातस्य सङ्गतः सुयशः सुतः शालीषुकस्ततस्तस्य सोमशर्मा भविष्यति शतधन्वा ततस्तस्य भविता तद्बृहद्रथः मौर्याह्येते दशनृपाः सप्तत्रिंशच्छतोत्तरं समाभुक्ष्यन्ति पृथिवीं कलौ कुरुकुलोद्वह हत्वा बृहद्रथं मौर्यं तस्य सेनापतिः कलौ पुष्यमित्रस्तु शुंगा वह स्वयं राज्यं करिष्यति अग्निमित्रस्ततस्तस्मात् सुजेष्ठो थ भविष्यति वसुमित्रो भद्रकश्च पुलिंदो भविता ततः ततो घोषसुतस्तस्माद् वज्रमित्रो भविष्यति ततो भागवतस्तस्माद् देवभूतिरिति श्रुतः शुंगादशैते भोक्ष्यन्ति भूमिं वर्षशताधिकम् ततः कणवानियं भूमिर्यास्यत्यल्पगुणानृप शृङ्गं हत्वा देवभूतिं कणवो मात्यस्तु कामिनं स्वयं करिष्यते राज्यं वसुदेवो महामतिः तस्य पुत्रस्तु भूमित्रस्तस्य नारायणः सुतः नारायणस्य भविता सुशर्मा विश्रुतः काणवायना इमे भूमिं चत्वारिंशच्च पञ्च शताी भोक्ष्यर्षाण्च कलौयुगे ह्वाकां सुशर्माण तद्भृतो वृषो बलि गांोक्ष्यंध्रजातीय कालमसत्तमः कृष्णनामाथ तदृता भविता पृथिवीपतिकर्णस्तपुत्र पौर्णमासस्तु तत्सु लम्बोदरस्तु तत्पुत्रस्तस्माच्चिबिलको नृपः मेघस्वातिश्चिबिलकादटमानस्तु तस्य च अनिष्टकर्मा हालेयस्तलकस्तस्य चात्मजः पुरीशभीरुस्तत्पुत्रस्ततो राजा सुनन्दनः चकोरो बहवो यत्र शिवस्वातिररिन्दमः तस्यापि गोमतीपुत्रः पुरीमान् भविता ततः मेदःशिराः शिवस्कन्दो यज्ञश्रीस्तत्सुतस्ततः विजयस्तत्सुतो भाव्यश्चन्द्रविज्ञः सलो मधिः एते त्रिंशन्नृपतयश्चत्वार्यब्दशतानि च षट्पञ्चाशच्च पृथिवीं भुक्ष्यन्ति कुरुनन्दन सप्ताभीरा आवभृत्या दशगर्दभिनो नृपः कङ्काः षोडशभूपाला भविष्यन्त्यतिलोलुपः ततोष्टौ यवनाभाव्याश्चतुर्दशतुरुष्ककः भूयोदश गुरुण्डाश्च मौना एकादशैव तु एते भुक्ष्यन्ति पृथिवीं दशवर्षशतानि च नवाधिकाञ्च नवतिं मौना एकादशक्षितिं भुक्ष्यन्त्यब्दशतान्यङ्गत्रीणि तैः संस्थिते ततः किलिकिलायां नृपतयो भूतनन्दोऽथवङ्गिरिः शिशुनन्दिश्च तद्भ्राता यशोनन्दिः प्रवीरकः इत्येते वै वर्षशतं भविष्यन्त्यधिकानि षट् तेषां त्रयोदशसुता भवितारश्च बाहलिकः पुष्पमित्रोऽथ राजन्यो दुर्मित्रोऽस्य तथैव च एककाला इमे भूपः सप्तान्ध्राः सप्तकोसलः विदूरपतयो भाव्या निषधास्तत एव हि मागधानां तु भविता विश्वस्फूर्जेः पुरञ्जयः करिष्यत्यपरोवर्णान् पुलिन्दय दुमद्रकान् प्रजाश्चाब्रह्मभूयिष्ठः स्थापयिष्यति दुर्मतिः वीर्यवान् क्षत्रमुत्साद्य पद्मवत्यां सवैपुरी अनुगङ्गामाप्रयागं गुप्तां भोक्ष्यति मेदिनीं सौराष्ट्रावन्त्याभीराश्च शूरा अर्बुदमालवः व्रत्याद्विजा भविष्य शूद्रप्राया जना शूद्रा चंद्रभागा कौंती काश्मीरमंडल भुक्ष्यूद्र व्रात्यादालेाशा ब्रह्मवर्चस तु्यक इमेराज एते भूभृत ए फलगुदास्ति फल्गुदास्तीव्रमन्यव स्त्रीबालाजघ्ना परदारधनाद्रृता उदितास्तमिताया अल्पसयुष असंकृता क्रियाहना रजसा तमसावृता प्रजास्ते भक्षिष्यी चाराजन्यू तन्नाथास्ते जनपदास्तच्छीलाचारवादिनः अन्योन्यतो क्षयं यास्यन्ति या पीड़िता श्रीमद्भागवते महापुराणे पारमहिया संहितायां द्वादश स्कंधे प्रथम श्रीकृष्णस्त